हरि ओम। ओम देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसोजहि। पठनार्थम समागताः छात्राः भवतां समेषां बहु धन्यवादाः। यतो हि भवन्तः समयेन आगच्छन्ति। धन्यवादस्य इदमेव कारणं यत् भवन्तः पठनार्थं समयेन आगच्छन्ति। अद्य षष्ठीकारकप्रकरणस्य यद् सूत्रं वर्तते यस्मात् सूत्रादारभ्य अद्य पाठः प्रचलिष्यति तत् सूत्रमस्ति नलोकाव्यनिष्ठा खलर्थत्रीणां। नलोकाव्यनिष्ठा खलर्थत्रीणाम् इत्यनेन सूत्रेण कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्ता या षष्ठी तस्याः षष्ठ्याः निषेधः विधीयते। तत्र न इति निषेधः न भवति। किं न भवति? तो कर्तृकर्मणोः षष्ठी न भवति। तत्र षष्ठी विधायकानि नाना सूत्राणि सन्ति। केन सूत्रेण प्राप्ता षष्ठी न भवति इति जिज्ञासायां कर्तृकर्मणोः कृति इति सूत्रस्यैव ग्रहणं कर्तव्यम्। इदमपि वक्तुं शक्यते यद् अभावज्ञाने प्रतियोगी विशेषित अभावज्ञाने प्रतियोगी ज्ञानं कारणं भवति। यथा घटो नास्ति इत्यत्र प्रतियोगी विशेषित अभावज्ञाने घटज्ञानस्य कारणता विद्यते। तत् एवञ्च अयं सिद्धान्तः वर्तते यत् प्रतियोगी विशेषित अभावज्ञाने प्रतियोगी ज्ञानस्य कारणता। अत्र अस्मिन् सूत्रे न इति पदं विद्यते। न इति पदं पठितं। नयर्थकः अत्र अभावः, नयर्थकः अत्र निषेधार्थकः। एवञ्च कस्य निषेधः करोति इति जिज्ञासायाम् उपस्थितत्वात् पूर्वसूत्रस्यैव ग्रहणं भवति, अर्थात् कर्तृकर्मणोः कृति इति। तथा च कर्तृकर्मणोः कृति इत्यनेन सूत्रेण प्राप्ता या षष्ठी सा षष्ठी एषु स्थलेषु न भवति। तानि च स्थलानि सन्ति ला उक अव्यय निष्ठा खलर्थ त्रीणामिति। ला इति लकारस्थानिकाः ये आदेशाः। एवमेव उक प्रत्ययः। अव्यय अर्थात अव्यय संज्ञकः प्रत्ययः। निष्ठा संज्ञकः प्रत्ययः। खलर्थ इति। अथ च त्रीणां त्रीनित्यत्र प्रत्याहारः विद्यते। यतः अनेन सूत्रेण कर्तृकर्मणो इति सूत्रेण प्राप्ता या षष्ठी तस्याः षष्ठ्याः निषेधः क्रियते। अतः यदि कर्तृकर्मणोः कृति इति सूत्रस्य अर्थं स्मरामः चेत् तदा अस्य सूत्रस्यापि अर्थकरणे अस्य सूत्रस्यापि अर्थबोधने सौकर्यं भविष्यति। तत् सूत्रस्य कर्तृकर्मणोः कृति इति सूत्रस्य कः अर्थः इति यदा विचार्यते, यदा स्मर्यते तदा इदमेव मनसि आगच्छति यद् कृदन्त पर्याप्ति शक्ति प्रयोज्य तत् कृत प्रत्यय प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं कर्तृत्वं च तस्मिन् कर्तरि कर्मणि च षष्ठी विभक्ति भवति। इदमेव अयमेव अर्थः अस्ति न कर्तृकर्मणोः कृति इति सूत्रस्य। अतः अनेन अस्य सूत्रस्य अर्थः किं भविष्यति? यदि ला इति पदं तो ला इति लकारस्थानिकाः आदेशाः। लकारस्थानिकाः आदेशाः के भवन्ति? तदा लटः सत्रिसानचौ अनेन सूत्रेण लटः स्थाने सत्रि विधीयते
अथ च सानच प्रत्ययः विधीयते। एवमेव क्वसु प्रत्ययः लटस्थानिकः, एवमेव कि प्रत्ययः ककिन प्रत्ययश्च इमौ प्रत्ययौ अपि लटस्थानिकौ। एवं इदमेव एवं रीत्या अयं निष्कर्षः आगच्छति यद् लकार स्थानिकाः ये आदेशाः। तो लकार स्थानिकत्वेन आदेशाः भवन्ति प्रत्ययाः एव। तो तद प्रत्ययेन निष्पन्नं यत् प्रातिपदिकं, तद प्रत्ययेन निष्पन्नं या तद प्रत्ययेन निष्पन्ना या सिद्धभूता क्रिया, तत्र तत् प्रत्यय प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्मणि तस्मिन् कर्मणि अथवा तस्मिन् कर्तरि च षष्ठी विभक्ति न भवति। एतदेव उक्तम् एतेषां प्रयोगे। प्रयोगः किं भवति? प्रयोगः शब्दवृत्तिधर्मः। अतः अर्थात शब्दवृत्तिधर्मः उच्चारणम्। शब्दवृत्तिधर्मः कः भवति? तो शब्दवृत्तिधर्मः भवति उच्चारणम्। तो एतेषाम् उच्चारणे, तो एतेषाम् उच्चारणे इत्यनेन किं तात्पर्यम्? अर्थात लकार स्थानिकाः ये प्रत्ययाः तैः प्रत्ययैः निष्पन्नानि यानि प्रातिपदिकानि तेषां प्रातिपदिकानां यस्मिन् वाक्ये उच्चारणं भवति तो तद कृत प्रत्यय प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्म यच्च कर्ता यः कर्ता तस्मिन् कर्तरि कर्मणि च षष्ठी विभक्ति न भवति। यथा क्रमेण उदाहरणम् आगच्छति, क्रमेण उदाहरणं दीयते दीक्षितेन यद् पूर्वं किम् उदाहरणं दत्तम् इति कुर्वन् कुर्वाणो वा सृष्टिं हरिः, हरिः सृष्टिं कुर्वन् कुर्वाणः। तो कुर्वन् कुर्वाणः इत्यत्र हरिं सृष्टिः हरिः सृष्टिं कुर्वन्, कुर्वन् इत्यत्र कः प्रत्ययः? कुर्वन् कुर्वन्तौ कुर्वन्तः। तो कुर्वन् इत्यत्र सत्रि प्रत्ययः। कुर्वाणः इत्यत्र कः प्रत्ययः? सानच प्रत्ययः। अतः लकार स्थानिकः यः आदेश प्रत्ययः, तो प्रकृते लकार स्थानिकः प्रत्ययः विद्यते सत्रि प्रत्ययः सानच प्रत्ययः। तो तत् सत्रि प्रत्ययेन निष्पन्नं प्रातिपदिकं विद्यते कुर्वन् इति। अस्मिन् कुर्वन् पदे अस्य कुर्वन् पदस्य यस्मिन् वाक्ये प्रयोगः तस्मिन् वाक्ये कर्मत्वेन यद् विवक्षितं भवति, अर्थात यस्य कर्म संज्ञा तस्य कर्मणः षष्ठी विभक्ति न भवति। तो कुर्वन् इत्यत्र क्री धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते सृष्टिपदे। अतः सृष्टिपदस्य कर्तृकर्मण सृष्टिपदे कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी प्राप्ता भवति। सा षष्ठी निषेधात् अत्र न भवति। तो हरिः सृष्टिं कुर्वन् अथवा कुर्वाणः। तो कुर्वाणः इत्यत्र सानच प्रत्ययः, कुर्वन् इत्यत्र सत्रि प्रत्ययः। सर्वत्र एवं भूतः एव अर्थः एवं भूता एव व्याख्या करणीया यद् लकार स्थानिकः यः प्रत्ययः तद प्रत्ययेन निष्पन्नः या तद प्रत्ययेन निष्पन्नं यत् प्रातिपदिकं तस्य प्रातिपदिकस्य यस्मिन् वाक्ये प्रयोगः तद वाक्य घटकः कृत प्रत्यय प्रकृतिभूत यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्म तस्मिन् कर्मणि षष्ठी न भवति। कुर्वन् कुर्वाणो वा सृष्टेः कुर्वन् कुर्वाणो वा हरिः सृष्टिं। तो कुर्वन् कुर्वाणो वा सृष्टिं हरिः उ न एतदनन्तरम् आगच्छति उ इत्यनेन
उ प्रत्यय सना संस भिक्ष उह उ इत्यनेन किं गृह्यते सना संस भिक्ष उह इत्यनेन सूत्रेण यह उ प्रत्यय भवति तेन उ प्रत्ययेन निष्पन्नं यत् निष्पन्नः यः शब्दः दिदृक्षु इति शब्दः दिदृक्षु इति शब्दस्य यस्मिन् वाक्ये प्रयोगः तद् वाक्यघटकः वाक्यघटकं यत् पदं कर्मत्ववाचकं अथवा कर्तृत्ववाचकं तस्मिन् कर्तरि कर्मणि षष्ठी न भवति। ते उक्तं हरिं दृदिक्षुः। तो हरिं दृदिक्षुः इत्यत्र देवदत्तः हरिं दृदिक्षुः। दृदिक्षुः इत्यत्र द्रष्टुम इच्छा दिदृक्षा, द्रष्टुम इच्छा दृदृक्षा। द्रष्टुम इच्छा इत्यस्मिन् विग्रहे सन प्रत्ययः भवति, तो दिदृक्षा भवति। दिदृक्षा इत्यस्मात् धातोः सना संस भिक्ष उह इत्यनेन सूत्रेण उ प्रत्ययः दिदृक्षा उ इति दशायाम अतो लोपः इत्यनेन सूत्रेण दिदृक्षा इत्यत्र अकारस्य लोपः भवति। अतः लोपानन्तरम् उकारेण सह संयोगः दिदृक्षुः इति। तद्दिदृक्षुः इति क्रिया दिदृक्षुः इति सत्यपि दिदृक्षुः इति शब्दस्य प्रातिपदिकत्वे सत्यपि प्रातिपदिकत्वे क्रियावाचकं सिद्धारूपाया क्रिया तस्याः क्रियावाचकं पदं दिदृक्षुः इति। तत् प्रकृतिभूतः धातुः द्रिधातुः अर्थात् दृशिर प्रेक्षणे या दृश्य ज्ञाने ज्ञानार्थको धातुः। तस्य अर्थः अस्ति ज्ञानानुकूलो व्यापारः। तद् व्यापार प्रयोज्य यद् फलं ज्ञान इति फलं तद् ज्ञानरूप फलस्य विषयता संबंधेन यः आश्रयः हरि इति तस्य कर्म संज्ञा प्राप्ता भवति। कर्मत्वं हारौ विद्यते। अतः कर्तृकर्मणोः कृत् इत्यनेन सूत्रेण षष्ठी विभक्ति प्राप्ता, किंतु सा षष्ठी अनेन सूत्रेण निषेधात् न भवति। न लोक अत्रत्र लपदस्य उदाहरणं जातम्, उक इति पदस्य उदाहरणं जातम्। एवमेव दैत्यान् धातुकः हरिः, हरिः दैत्यान् घातुकः। तो हरिः दैत्यान् धातुकः इति अत्रापि उकै प्रत्ययः विद्यते। तो धातुक इति शब्दे उकै प्रत्ययस्य विद्यमानत्वाद् अत्रापि दैत्यपदात् या षष्ठी प्राप्ता भवति कर्तृकर्मणोः कृत् इत्यनेन सूत्रेण सा षष्ठी अत्र न जायते। अग्रे उक्तं कमेः अनिषेधः। कम धातुः इच्छायां वर्तते। तो कम धातुः कमुकान्तौ। कम धातुना यदा उकै प्रत्ययः क्रियते तद उकै प्रत्यय निष्पन्नं यत् प्रातिपदिकं तस् साध्य यत् प्रातिपदिकं तस्मिन् प्रयोगे तस्मिन् तस्य प्रातिपदिकस्य यस्मिन् वाक्ये प्रयोगः तद वाक्यघटकस्य कर्मवाचकस्य पदस्य प्राप्ताया कर्मवाचकेन पदेन प्राप्ताया षष्ठी सा षष्ठी न निषिध्यते। कमेः अनिषेधः। यथा हरिः लक्ष्म्याः कामुकः। अत्र कमुकान्तौ इत्यस्मात् धातोः उकै प्रत्ययः। उकै प्रत्यये कृते सति कामुक इति शब्दः निष्पद्यते। कामुक इत्यत्र उकै इति कृत प्रत्ययः। अतः कृत प्रत्यय सहयोगेन उपस्थापित कृत प्रत्यय सहयोगेन यत्र कृत प्रत्यय प्रकृतिभूतः धातुः कम धातुः तद् धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते लक्ष्मी पदे। अतः लक्ष्मी पदे इत्यत्रापि कर्तृकर्मणोः कृत् इत्यनेन सूत्रेण षष्ठी प्राप्ता भवति। अनेन सूत्रेण निषेधः भवितव्यः। किन्तु कमेः अनिषेधः इति वार्तिकेन कर्तृकर्मणोः कृति इति सूत्रस्य यत् निषेधकं सूत्रं
तस्य सूत्रस्य निषेधः क्रियते अर्थात प्रतिपसवः प्रतिपसवं प्रतिपसवोऽयम् अयम् इदं वाक्यं प्रतिपसवोऽयम् इदं वाक्यम् अर्थात निषेधस्य निषेधकः तो लक्ष्म्यः कामुकः हरि। अव्ययस्य उदाहरणं दीयते कृदन्ते केचन एवं भूताः प्रत्ययाः सन्ति येषां प्रत्ययानां विधाने तद प्रकृति प्रत्यय विशिष्ट समुदायस्य अव्यय संज्ञा भवति। यथा अक्त्वा प्रत्ययः यस्माद् धातोः अक्त्वा प्रत्ययः भवति, यस्माद् धातोः तुमुन प्रत्ययः भवति। तो तुमुन प्रत्ययः तद तुमुन प्रत्ययस्य या प्रकृति एतद उभय विशिष्टः या समुदायः तस्य समुदायः तस्य अव्यय संज्ञा भवति। यथा कर्तुमिति, कर्तुमित्यत्र तुमुन प्रत्ययः तुमुन प्रत्ययेन निष्पन्नं यद् प्रातिपदिकं कर्तुमिति विद्यते तत्प्रातिपदिकम् अव्यय संज्ञकम्। एवमेव यत्र अक्त्वा प्रत्ययः भवति अक्त्वा प्रत्यय निष्पन्नं यद् प्रातिपदिकं भवति तत्प्रातिपदिकम् अपि अव्यय संज्ञकं भवति। अतः अव्ययेन इत्यत्र इदमेव स्वीकर्तव्यं यद् एन प्रत्यय विधाने सति यस्य प्रातिपदिकस्य अव्यय संज्ञा जाता तद अव्यय संज्ञकं यत् प्रातिपदिकं तत् प्रातिपदिके यः कृत प्रत्ययः तत् कृत प्रत्ययस्य यः प्रकृतिभूतः धातुः तद् धात्वर्थ क्रिया निरूपितं यत् कर्तृत्वं कर्मत्वं वा तस्मिन् कर्तरि कर्मणि षष्ठी विभक्तिः न भवति। यथा देवदत्तः यथा हरिः जगत् सृष्ट्वा। तो सृष्ट्वा इत्यत्र सृज विसर्गे सृज विसर्गे इत्यस्मात् धातोः अक्त्वा प्रत्ययः अक्त्वा प्रत्यय कृते सृति सृष्ट्वा इति रूपं भवति। सृष्ट्वा इति प्रातिपदिकम् अव्यय संज्ञकम् अव्यय संज्ञकत्वात् तस्मिन् अव्यय संज्ञकत्वात् सृष्ट्वा इति शब्दस्य यस्मिन् वाक्ये प्रयोगः तद् वाक्य घटकीभूतः या तद्वाक्य घटकीभूतं यत् कर्मवाचकं पदं तस्मिन् कर्मवाचके पदे षष्ठी विभक्ति न भवति। यथा उदाहरणं किं दत्तं जगत् सृष्ट्वा। तो अव्यय संज्ञकं प्रातिपदिकं विद्यते सृष्ट्वा इति प्रातिपदिके धातुः विद्यते सृज प्रत्ययः विद्यते अक्त्वा। तो अक्त्वा प्रत्ययस्य प्रकृतिभूतः धातुः सृज धातुः तद्धात्वर्थ क्रिया निरूपितं कर्तृत्वं हरौ विद्यते कर्मत्वंच जगत् पदे विद्यते। अतः जगत् पदस्य कर्म संज्ञा एवंच कर्तृकर्मणो इति सूत्रेण षष्ठी विभक्ति प्राप्ता किंतु सा षष्ठी अत्र न भवति अनेन सूत्रेण निषेधात्। एवमेव द्वितीय प्रत्ययस्य उदाहरणं प्रदीयते सुखं कर्तुं देवदत्तः सुखं कर्तुं। तो सुखं कर्तुं इत्यत्रापि क्री धातुः अर्थः उत्पत्ति अनुकूल व्यापारः। उत्पत्ति अनुकूल व्यापारार्थकात् क्री धातोः यदा तुमुन प्रत्ययः तदा कर्तुम् इति शब्दः निष्पद्यते। कर्तुम् इत्यस्मिन् शब्दे यः तुमुन प्रत्ययः तेन तुमुन प्रत्यय कारणेनैव कर्तुम् इति समुदायस्य कर्तुम् इति प्रातिपदिकस्य अव्यय संज्ञा भवति। तो अव्यय संज्ञकं यत् प्रातिपदिकं कर्तुम् इति तद् प्रकृतिभूतः यः धातुः क्री धातुः तद् धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते कुत्र सुख पदे। अतः तत्र षष्ठी प्राप्ता भवति कर्तृकर्मणो इति सूत्रेण किंतु सा षष्ठी अत्र न भवति अनेन सूत्रेण निषेधात्। न लोकाव्य निष्ठा संज्ञा केन सूत्रेण केषां प्रत्ययानां भवति तदा भवन्तः जानन्ति एव यद् अक्ता अक्तवो तु निष्ठा अक्ता प्रत्ययस्य अथ च अक्तवो तु प्रत्ययस्य निष्ठा संज्ञा भवति।
तो निष्ठा संज्ञकेन प्रत्ययेन निष्पन्नम यत् प्रातिपदिकं भवति तस्मिन् प्रातिपदिके या तस्मिन् प्रातिपदिके निष्ठा संज्ञक प्रत्ययस प्रकृतिभूतः यः धातुः तद्धातुर्थ क्रिया निरूपितस्य यत्र कर्मत्वं कर्तृत्वं च विद्यते तस्मिन् कर्तरि कर्मणि षष्ठी न भवति। यथा विष्णुना हता दैत्याः दैत्याः विष्णुना दैत्याः हताः। तो हताः इत्यत्र हन धातुः हन धातोरर्थः अस्ति प्राणवियोगानुकूलो व्यापारः। प्राणवियोगानुकूल व्यापारार्थकात् हन धातोः अक्ता प्रत्ययः सति अक्ता प्रत्यय कृते सति हतः इति रूपं भवति। प्रथमा बहुवचने हताः। यतः हन धातुः सकर्मकः अतः अत्र अक्ता प्रत्ययः कर्मणि रूपे अर्थे। तत्र हन धात्वर्थ क्रिया निरूपितं कर्मत्वं कुत्र विद्यते? तो हन धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते दैत्यपदे। अतः दैत्यपदात् षष्ठी विभक्ति भवितव्या, किंतु नलोकाव्यति सूत्रेण निषेधात् अत्र षष्ठी विभक्ति न भवति। यतः हताः इत्यत्र कर्मणि प्रत्ययः एवंच कर्म प्रत्यय स्थले कर्मानुसारिणी क्रिया वचनं च भवति। अतः अत्र हताः यतः दैत्याः इत्यत्र बहुवचनम् अतः हताः इत्यत्रापि बहुवचनम्। एवमेव विष्णु इत्यत्र अनुक्तकर्ता विद्यते। अनुक्तकर्तृत्वात् विष्णुपदात् तृतीया विष्णुना दैत्याः हताः अथवा विष्णुः दैत्यान् हतवान्। विष्णुः दैत्यान् हतवान् अत्र अक्तौतु प्रत्ययः अक्तौतु प्रत्ययस्य प्रकृतिभूतः धातुः हन धातुः तद्धात्वर्थ क्रिया या क्रिया प्राणवियोगानुकूलो व्यापारात्मिका क्रिया तद व्यापारजन्यं यत् फलं प्राणवियोग रूपं फलं तद फलस्य आश्रयः दैत्य इति। अतः दैत्यपदस्य कर्म संज्ञा कर्मत्वादत्र षष्ठी प्राप्ता, किंतु नलोकाव्य इत्यनेन निष्ठा इति पठित निष्ठा इति कारणेन निषेधः भवति। दैत्यान् हतवान् विष्णुः। खलर्थाः इत्यस्य उदाहरणं ददाति। यद् ईषत्करः प्रपञ्चः ईषत्करः प्रपञ्चः हरिणा हरिणा